श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् 51 सर्गः हनूमत् उपदेशः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रः तमुवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तस्तवालयं राक्षसेन्द्रहरीशस्त्वां भ्राता कुशलमब्रवीत्। भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यम् इहं चामुत्र चक्षमं। राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः। ज्येष्ठस्तस्य महाबाहुः पुत्रः प्रियकरः प्रभुः पितुर्निदेशान् निष्क्रान्तः प्रविष्टो दण्डकावनं। लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः। तस्य भार्या वने नष्टा सीता पतिमनुव्रता वैदेहस्य सुता राज्ञो जनकस्य महात्मनः। समार्गमाणस्तां देवीं राजपुत्रः सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः। तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं। ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं सुग्रीवस्थापितो राज्ये अर्युरुक्षाणां गणेश्वरः। त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः रामेण निहतः सङ्ख्ये शरेणैकेन वानरः। स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः। तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यदश्चोपरि चाम्बरे। वैनतेयसमाः केचित् तत्रानिलोपमाः असङ्गगतयः शीघ्रा हरिवीरा महाबलाः। अहं तु हनुमान् नाम मारुतस्य उरसः सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं। समुद्रं लङ्घयित्वैव तां दिदृक्षुरिहागतः भ्रमता च मया दृष्टा गृहे जनकात्मजा। तद्भवान् दृष्टधर्मार्थः तपः कृतपरिग्रहः परदारान् महाप्राज्ञ नोपरोद्धुं त्वमर्हसि। न हि धर्मविरुद्धेषु बह्वपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः। कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शरणामग्रतस्थातुं शक्तो देवासुरेष्वपि। न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य व्यलीकं यः कृत्वा सुखमवाप्नुयात्। तत्त्रिकालहितं वाक्यं धर्म्यमर्थानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतिदीयतां। दृष्टा हीयं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यच्चेषं निमित्तं तत्र राघवः। लक्षितेयं मया सीता तथा शोकपरायणा गृह्ययां नाभिजानासि पञ्चास्यामिव पन्नगीं। नेयं जरयितुं शक्या सासुरैरमरैरपि विषसंसृष्टमत्यर्थं भुक्तमन्नमिवौजसा। तपः सन्तापलब्धस्ते योऽयं धर्मपरिग्रहः न स नाशयितुं न्याय आत्मप्राणपरिग्रहः। अवध्यतां तपोभिर्यां भवान् समनुपश्यति आत्मनः सासुरैर्देवैर्हेतुस्तत्राप्ययं महान्। सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः। हरीश्वरो हि सुग्रीवो राघवः स तु मानुषः। तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारम् अधर्मफलसंहितं। तदेव फलमन्वेति धर्मश्चाधर्मनाशनः। प्राप्तं धर्मफलं तावत् भवता नात्र संशयः। फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यसे जनस्थानवधं बुद्ध्वा वालिवधं तथा
रामसुग्रीवसख्यं च बुद्ध्यस्वहितमात्मनः कामं खल्वहमप्येकः स वाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तः तस्यैष तु निश्चयः रामेण हि प्रतिज्ञातम् अत्युरुक्षगणसन्निधौ उत्सादनम् अमित्राणां सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनस्त्वद्विधो जनः यां सीतेति अभिजानासि येयं तिष्ठति ते वशे कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीं तदलं कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षममात्मनि चिन्त्यतां सीतायास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साटप्रतोलिकां स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारांश्च लङ्कां च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य स भूतान् सचराचरान् पुनरेव तथा स्रष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रस्सुरनायको वा त्रातुं न शक्तायुधिरामवध्यं स सौष्ठवोपेतमदीनवादिनः कपेर्निशम्याप्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वधं महाकपेः इत्याश्री श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमत्सुन्दरकाण्डे 51 सर्गः।